ओम श्री केशवाय नमः। नारायणाय नमः। माधवाय नमः। ऋषिकेशाय नमः। गोविंदाय नमः। अथ नवमः अध्यायः। तो अब हम नवा अध्याय पढ़ेंगे। इसमें दुर्वासा जी के शाप से इंद्र का पराजय, ब्रह्मा जी की स्तुति से प्रसन्न हुए भगवान का प्रकट होकर देवताओं को समुद्र मंथन का उपदेश करना तथा देवता और दैत्यों का समुद्र मंथन, यह कथा सुनेंगे। पहले मैं सारा संस्कृत में पढ़ूंगा, उसके बाद में हिंदी में उसका अर्थ बताऊंगा। श्री पराशर उवाच। इदं च शृणु मैत्रेय यत्पृष्टोऽहं मिहं त्वया। श्रीसम्बन्धं मयापेत श्रुतमासीन्मरीचितः। दुर्वासा शङ्करस्यांसश्चार पृथ्वी मिमां सददर्श सृजं देव्यां ऋषिर्विद्याधरी करे। सन्तानकानामखिलं यस्या गन्धेन वासितम् अधिसेव्यं भूतबृहन् तद्वनं वनचारिणाम् उन्मत्तव्रतद्रग्वे प्रस्तां दृष्ट्वा शोभनां सृजं तां ययाचे वरारोहां विद्याधरवधूं ततः याचिता तेन तन्वङ्गी मालां विद्याधराङ्गना ददौ तस्मै विशालाक्षी सादरं प्रणिपत्यतम् तामादायात्मनो मूर्ध्नि सृजन्मुक्त रूपधृक् कृत्वा सा विप्रो मैत्रेय परिबभ्राम मेदिनीं सददर्श तमायान्ताममुन् मक्तैरावते स्थितं त्रैलोक्याधिपतिं देवं सा देवैः सचीपतिं तमात्मानः तमा तामात्मनः सशीर्षः सृजन्मुन्मत्तष्टपदाम् आदाय मरराजाय चिक्षेपोन्मत्तवन्मुनिः गृहीत्वा मरराजेन सृगैरावतमूर्धनि न्यस्तारराज कैलास शिखरे जाह्नवी यथा मन्दादकारिताक्षोऽसौ गन्धाकृष्टेन वारणः करेणाघ्राय चिक्षेपदाम सृजं धरणीतले तथा चुक्रोध भगवान् दुर्वासा मुनिसत्तमः मैत्रेय देवराजं तं क्रुद्धश्चेतदुवाच। दुर्वासा उवाच। ऐश्वर्यं ददुष्टात्मन्नतिस्तब्धोऽसि वासव श्रियो धाम सृजं यस्त्वं मद्यक्तां नाभिनन्दसि प्रसाद इति नोक्तं ते प्रणिपात पुरःसरं हर्षोदफुल्लकपोलेन न चापि शिरसा धृता मया दत्तामिमां मालां यस्मान् बहुमन्यसे त्रैलोक्यश्रीरतो मूढ विनाशमुपयास्यति मां मन्यसे त्वं सदृशं नूनं शक्रैतराद्विजैः अधोवमानमस्या अव अधोवमानमस्मासु मानिना भवता कृतं मद्यक्ता भवता यस्मात् क्षिप्ता माला महीतले तस्मात् प्रणष्ट लक्ष्मीकं त्रैलोक्यं ते भविष्यति यस्य संजातकोपस्य भयमेति चराचरं तं त्वं मामतिर्गर्वेण देवराजावमन्यसे। श्रीपराशर उवाच। महेन्द्रो वारणः स्कन्धा दावतीर्य त्वरान्वितः प्रसादायामास मुनिं दुर्वासक समकल्मषम प्रसाद्य मनः स तदा प्रणिपात पुरःसरम् इत्युवाच सहस्राक्षं दुर्वासा मुनिसत्तमः। दुर्वासा उवाच। नाहं कृपालुहृदयो न च मां भजते क्षमान्यते मुनतः शक्र दुर्वास सममेहि मां गौतमादिभिर्न्यस्त्वं गर्वमारोपितो मुधा अक्षान्तिसार सर्वस्वं दुर्वास समवेहि मां वसिष्ठाद्यैर्दया सारैः स्तोत्रं कुर्वद्भिरुच्चकैः गर्वं गतोऽसि येनैवं मामप्यद्यावमन्यसे ज्वलज्जट्टाकलापस्य भ्रुकुटिकुटिलं मुखं निरीक्ष्य कस्रे भुवने मम यो न गतो वयं नाहं क्षमिष्ये बहुना किमुक्तेन शताक्रतो विडम्बनामिमां भूय करोष्यनुनयात्मिकाम्
श्रीपराशर उवाच इत्युक्त्वा प्रययौ विप्रो देवराजो पीतं पुनः आरुह्येरावतं ब्रह्मण प्रययावमरावतीं तथा प्रभृति निःश्रीकं सशक्रं भुवनत्रयं मैत्रेयसा मैत्रेयासीदपध्वस्तं सङ्गक्षीणो सधि विरुधं न यज्ञा समवर्तन्त न तपस्यन्ति तापसा न च दानादिधर्मेषु मनः चक्रे तदा जनः निसक्त्वा सकला लोका लोभाद्युपहतेन्द्रियाः स्वेल्पिः बभूवस्ते शविलासादिजोत्तमा यदा सक्तं ततो लक्ष्मीः सक्तं भूत्य नुसारि च निःश्रिकाणां कुतः सक्त्वं विना तेन गुणाः कुतः बलशौर्याद्य भावश्च पुरुषाणां गुणैर्विना लङ्घनीयः समस्तस्य बलशौर्यविवर्जितः भवत्यपद्वस्थमतिर्लिङ्गितः प्रथिता पुमान् एवमत्यन्तनिः श्रीके त्रैलोक्ये सक्त्ववर्जिते देवान् प्रतिबलोद्योगं चक्रुर्धैर्ये चक्रुदैत्ये यदानवाः लोभाभिभूताः निःश्रीका दैत्या सत्त्वविवर्जिताः श्रिया विहीनैर्निःसक्त्वे देवे चक्रुस्ततोरणं विजिता स्त्रीदशा दैत्यैरिन्द्राद्याः शरणं ययुः पितामहं महाभागं हुताशना पुरोगमा यथा वक्तथितो दैवैर्ब्रह्मा प्राह ततः सुरान् परावरेशं शरणं व्रजध्वमा सुरार्दनम् उत्पक्ते स्थिते नाशानां हेतुमीश्वरं प्रजापतिपतिं विष्णुं मनन्तं पराजितं प्रधान पुंसोरजयोः कारणं कार्यभूतयो प्रधान पुंसोरजयो कारणं कार्यभूतयो तार्तेहरं विष्णुं स वः श्रेयो विधास्यति। श्रीपराशर उवाच एवमुक्त्वा सुरान् सर्वान् ब्रह्मालोकपितामहः क्षीरोदस्योत्तरं तीरं तैरेव सहितो ययौ स गत्वा त्रिदशैः सर्वैः समवेतः पितामहः तुष्टाव वाग्भरिष्टाभिः परावर्पतिं हरिं ब्रह्मो उवाच नमामि सर्वं सर्वेशमानन्दमजमव्ययं लोकधाम धराधारं प्रकाशं वेदिनं नारायणमणीयान् सम्मेषा शेषाण मणीयसां समस्तानां गरिष्ठं च भुरादीनां गरीयसां यत्र सर्वं यदा सर्वम् उत्पन्नं मत्पुरः सरं सर्वभूतश्च यो देव पराणामपि यः परः परस्मात् पुरुषत् परमात्मा स्वरूपधृक् योगिभिश्चिन्तयते योऽसौ मुक्तिर्हेतोर्मुमुक्षुभिः सक्त्वादयो न सन्तीशे यत्र च प्राकृता गुणाः सा शुद्धा सर्वशुद्धेभ्यः पुमानाद्यः प्रसीदतु कलाकाष्ठा मुहूर्तादे कालसूत्रस्य गोचरे यस्य शक्तेन शुद्धस्य स नो विष्णुः प्रसीदतु प्रोच्यते परमेशो हि या शुद्धोऽप्युपचारतः प्रसीदतु स नो विष्णुरात्मा यः सर्वदेहिनां यः कारणं च कार्यं च कारणस्यापि कारणं कार्यस्यापि च यः कार्यं प्रसीदतु स नो हरिः कार्यकार्यस्य यत्कार्यस्यापि यः स्वयं तत्कार्यकार्यभूतो यस्ततश्च प्रणता स्मतां कारणं कारणस्यापि तस्य कारणं तत्कारणानां हेतुं तं प्रणता स्म परमेश्वरं भोक्तारं भोग्यभूतं च सृष्टारं सज्जमेव च कार्यकर्तास्वरूपं तं प्रणताः स्म परं पदं विशुद्धबोधवन्नित्यम् अजमक्षायामवाययम् अव्यक्तमाविकारं यत्तद्विष्णोः परमं पदं न स्थूलं न च सूक्ष्मं यन्न विशेषण गोचरं तत्पदं परमं विष्णो परमामः सदामलम् यस्यायुताशुतांशांशे विश्वशक्तिरियं स्थिता परब्रह्मस्वरूपं यत्प्रणामासमवययं यद्योगिना सदोद्युक्ताः पुण्यपापक्षये पश्यन्ति प्रणवे चिन्त्यं तद्विष्णोः परमं पदं यन्न देवा न मुनयो न चाहं न च शङ्कर जानन्ति परमेशस्य तद्विष्णोः परमं पदं शक्तयो
यस्य देवस्य ब्रह्म विष्णु शिवात्मिका भवन्त्य भूतपूर्वस्य त विष्णु परमं पदं सर्वेश सर्वभूतात्मा न सर्वाश्रयाच्युत प्रसीद विष्णु भक्तानां व्रजनो दृष्टिगोचरं। श्रीपराशर उवाच इत्युदीरितमार्कण्य ब्रह्मणि स्त्रीदशास्ततः प्रणम्योचु प्रसीदेति वृजनो दृष्टिगोचरम्। यन्नायं भगवान् ब्रह्मा जानाति परमं पदं तन्नताः स्म जगद्धाम तव सर्वगताच्युत। इत्यन्ते वचस्तेषां देवानां ब्रह्मणः तदा तथा उच्युर्देव वर्षयः सर्वे बृहस्पति पुरोगमा आद्यो यज्ञपुमान्नीड्यः पूर्वेशां यश्च पूर्वजः तन्नताः स्म जगत्सृष्टुः सृष्टारमविशेषणं भगन्भूत भविष्य येषा यज्ञमूर्ते धराव्यय प्रसीद प्रणतानां त्वं सर्वेषां देहि दर्शनम्। एषा ब्रह्मा सहास्माभिः सह रुद्रे स्त्रीलोचनः सर्वादित्येह समं पूषां पावकोऽयं सह अग्निभिः अश्विनौ वसवश्चे मे सर्वे चैते मरुद्गणाः साध्या विश्वे तथा देवा देवेनश्च यमीश्वरः देवेन्द्रश्चायमीश्वरः देवेन्द्रश्चायमीश्वरः प्रणाम प्रवणानाथ दैत्यसैन्यैः पराजिताः शरणं तवामनुप्राप्ताः समस्ता देवतागणाः। श्रीपराशर उवाच एवं संस्तूयमानस्तु भगवान् चक्रधृक् जगामदर्शनं तेषां मैत्रेय परमेश्वरः तं दृष्ट्वा ते तदा देवाः शङ्खचक्रगदाधरम् अपूर्वरूपसंस्थानं तेजसां राशिमूर्जितं प्रणम्य प्रणता सर्वे संक्षो भस्तिमितेक्षणा तुष्टुः पुण्डरीकाक्षं पितामहः पुरोगमाः देवा ऊचुः नमो नमो विषेयस्तं तवं ब्रह्मा त्वं पिनाकधृक् इन्द्रस्त्वमग्नि पवनो वरुण सविता यमः वसवो मरुतः साध्या विश्वे देवगणाः भवान् योऽयं तवाग्रतो देव समीपं देवतागणः स त्वमेव जगत्सृष्टा यदा सर्वगतो भवान् त्वं यज्ञस्त्वं वषट्कारस्त्वमोङ्कारः प्रजापतिः त्वं यज्ञस्त्वं वषट्कारः त्वमोङ्कारः प्रजापतिः विद्या वैद्यं च सर्वात्मा त्वन्मयं चाखिलं जगत्त्वामार्ता शरणं विष्णो प्रयाता दैत्यनिर्जिताः वयं प्रसीद सर्वात्मं तेजसाप्य ययस्वनः तावदार्तिस्तथा वाञ्छा तावन्मोहस्तथा सुखं यावन् याति शरणं त्वामशेषा धनाशनं त्वं प्रसादं प्रसन्नात्मन् प्रपन्नानां कुरुष्वनः तेजसां नाथ सर्वेषां स्वशक्त्याप्यायानं कुरु। श्रीपराशर उवाच एवं संस्तूयमानस्तु प्रणतैरमरैर्हरिः प्रसन्नदृष्टिर्भगवानैदमाह स विश्वकृत् तेजसो भवतां देवा करिष्याम्युपबृंहणं वदाम्यहं यत्क्रियतां भवद्भिस्तदिदं सुरा आनीय सहिता दैत्ये क्षीराब्धौ सकलौषधिः प्रक्षिप्यात्रामृतार्थं ता सकला दैत्यदानवैः प्रक्षिप्यात्रामृतार्थं ता सकला दैत्यदानवैः मन्थानं मन्दरं कृत्वा नेत्रं कृत्वा च वा सुखिं मथ्यताममृतं देवाः सहाये मय्यवस्थिते सामपूर्वं च दैते यास्तत्र सहायकर्मणि सामान्यफलभोक्तारो यूयं वाच्या भविष्यत मध्यमाने च तत्राब्धौ यत्स मुत्पत्सत्यते मृतं तत्पानाद्विलीनो यूयं मराश्च भविष्यत तत्पानाद्विलीनो तत्पानाद्विलीनो यूयं मराश्च भविष्यत तथा चाहं करिष्यामि ते यथा त्रिदशाद्विषः न प्राप्स्यन्त्यमृतं देवा केवलं क्लेशभागिनः। पराशर उवाच श्रीपराशर उवाच इत्युक्ता देवदेवेन सर्व एव तदासुरा सन्नानमासुरैः कृत्वा यत्नवन्तो मृत भवन्नानौषधिः समानीय देवदैतेय दानवा क्षिप्त्वा क्षीराब्धि पयसि शरद ब्राह्म
लत्वशी मंदरम कृत्वा नेत्रं कृत्वा च वासुकिं ततो मथितुमारब्धा मैत्रेय तरसामृतं विबुधाः सहिताः सर्वे यथा पुच्छं तथा कृता कृष्णेन वासुकीर्दैत्याः पूर्वकाये निवेशिता ते तस्य मुखनिश्वास वहनीताप हतत्विषः निस्तेजसोऽसुराः सर्वे बभूवुर मितौजसः तेनैव मुखनिश्वास वासवायुना बलाहकैः पुच्छप्रदेशे वर्षद्भिस्तदा चाप्यायिताः सुराः क्षीरोदमध्ये भगवान् कूर्मरूपी स्वयं हरिः मन्थनाद्रेरधिष्ठानं भ्रमतो भून्महामुने रूपेणान्येन देवानां मध्ये चक्रगदाधर चकर्ष नागराजानं दैत्यमध्ये परेण च उपर्याक्रान्तवाङ्शैलं बृहद्रूपेण केशवः तथा परेण मैत्रेय यन्न दृष्टं सुरासुरैः तेजसा नागराजानं तथाप्यायित वान् हरिः अन्येन तेजसा देवानुपमृहेत वान् प्रभुः मत्यामाने ततः तस्मिन् क्षीराब्धौ देवदानवैः हविर्धामावभवत्पूर्वं सुरभिः सुरपूजिता जगमुर्मुदं तवो ततो देवादानवाश महामुने व्याक्षिप्तचेतस चैव बभूवः स्थिमिति क्षणा किमेतादिति सिद्धानां दिवि चिन्तयतां ततः बभूव वारुणी देवी मदा धूर्णितलोचना कृतावर्ता ततस्तस्सम्मात क्षीरोदा द्वासयं जगत् गन्धेन पारिजातो बुद्ध्येव स्त्रीनन्द नस्तरुः रूपौदार्य गुणोपेतस्तथा चाप्सरसां गणः क्षीरोदधेः समुत्पन्नो मैत्रेय परमाद्भुतः तथा क्षीरा तथा शीतान्शुर्भवञ्जङ्ग्रहे तं महेश्वरः जगृहुश्च विषं नागा क्षीरोदब्धि समुत्थितं ततो धन्वन्तरिर्देव श्वेताम्बरधरः स स्वयं बिभ्रत्कल्मण्डलं पूर्णममृतस्य समुत्थितः तथा स्वस्थमनस्कास्ते सर्वे दैते यदानवा बभूवमुदिता सर्वे मैत्रेय मुनिभिः सह तथा स्फुरत्कान्तिमती विकासी कमले स्थिता श्रीदेवी पयसस्तस्मा दुदभूता धृतपङ्कजा ताम तुष्टुर्बमुर्दायुक्ता श्रीसुक्तेन महर्षयः ताम तुष्टुर्बमुर्दायुक्ता श्रीसुक्तेन महर्षय विश्वास सुमुखास्तस्या गन्धर्वा पुरतो जगु धृताची प्रमुखास्तत्र ननृतश्चाप्सरो गणाः गङ्गाद्या सरितस्तो यैः स्नानार्थम उपतस्थिरे दिग्गजा हेमपात्रस्तथामधाय थमादाय विमलं जलं स्नापयांचक्रिरे देवीं सर्वलोकमहेश्वरीं क्षीरोदोरूपधृक्तस्यै मालामालं लानपङ्कजां मालां लान पंकजां ददौ विभूषणान्यंगे विश्वकर्मा चकारः ददौ विभूषणान्यंगे विश्वकर्मा चकारः दिव्यमाल्याम्बरधरा स्नाता भूषणभूषिता पश्यतां सर्वदेवानां ययौ वक्षस्थलं हरे तया विलोकिता देवा हरिवक्षस्थलस्थया लक्ष्मया मैत्रेय सहसा परां निवृत्तिमा गता उद्वेगं परमं जग्मुहुर्दैत्या विष्णु पराङ्मुखा त्यक्ता लक्ष्म्या महाभागा विप्रचित्ते पुरोगमा ततस्ते जहु जगृहुर्दैत्या धनवन्तरीकरस्थितं कमण्डलो महावीर्य यत्रास्ते अमृतमुत्तमं माया मोहयित्वा तान् विष्णु स्त्रीरूपसंस्थिता दानवेभ्यः तदादाय देवेभ्यः प्रददौ प्रभु वृता पपुसुरगणाः शक्राद्यास्तद्यतामृतम् उद्यतायुध निःत्रिंशा दैत्यास्तांश समाभ्ययुः पीतेऽमृते च बलिभिर्देवे दैत्य च मुस्तदा पद्यमाना दिशो भेजे पातालं च विभेश वै ततो देवा मुदा युक्ता शङ्खचक्रगदाभृतं प्रणिपत्य यथा पूर्वमाशासक्त त्रिविष्टपं तदा प्रसन्नभाः सूर्यः प्रययौ स्वेन वर्त्मनां ज्योतिषीं च ज्योतिंषि च यथा मार्गं
युर्मुनिस्सत्तम जज्वाल भगवान् चोच्चैश्चारुदीप्तर्विभावसुः धर्मे च सर्वभूतानां तदा मोतिरजायत त्रैलोक्यं च श्रियाजुष्टं बभूव द्विजसत्तम शक्रश्च त्रिदश श्रेष्ठः पुनः श्रीवान् जायत सिंहासनगतः शक्र सम्प्राप्य त्रिदिवं पुनः दैवराजे स्थितो देवीं तुष्टा वाब्जकरं ततः इंद्र उवाच नमस्ये सर्वलोकानां जननीभ्य संभवां श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियां महं त्वं सिद्धिस्त्वं सुधा स्वाहा सुधा त्वं लोकपावनी संध्या रात्रिः प्रभा भूतिर्मेधा श्रद्धा सरस्वती यज्ञ विद्या महाविद्या गुह्य विद्या च शोभने आत्मविद्या च देवी तम विमुक्ति फलदायिनी आन्वीक्षिकी त्रैर्वार्ता दंडनीति स्तोमेव च सौम्या सौम्ये जगद्रूपे स्तवयेत द्वे विपूरितं का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अद्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्ट प्रायमभवक्त वेदानीं समेधितं दारापुत्रा तथा गारा सुहृद्धान्य धनादिकं भवत्येतन्महाभागे नित्यं त्वदीक्षण मृडां त्वदीक्षणान्नरणां शरीरारोग्यमेश्वर्यमरीपक्षक्षयसुखं देवी त्वदृष्टिदृष्टानां पुरुषाणां न दुर्लभं त्वं माता सर्वलोकानां देवदेवो हरिः पिता त्वयेद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं मा नाकोशं तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथः सर्वपावनी मा पुत्रान् मा सुहृद्वर्गं मा पशून्मा विभूषणं त्यजेथा मम देवस्य विष्णोर्वक्षः स्थलालये सक्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यज्यन्ते ते नराः सद्यः सन्त्यक्ता ये त्वया मले त्वया विलोकिता सद्यः शीलाद्यैर्खिलैर्गुणैः कुलैश्वर्यैश्च युज्यन्ते पुरुषा निर्गुणा अपि स श्लाघ्य स गुणी धन्य स कुलीनः स बुद्धिमान् स शूर स च विक्रांतो यस्त्वया देवी वीक्षितः सद्यो वैगुण्यमायान्ति शीलाद्या सकला गुणा पराङ्मुखी जगद्धात्री यस्य तं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणाञ्जीव्यापि वेदसा प्रसीद देवी पद्माक्षी मांस्मांस्त्याक्षी कदाचन श्रीपराशर उवाच एवं श्रीसंस्तुता सम्यक् प्राह देवी शताक्रतुं शृण्वतां सर्वदेवानां सर्वभूतास्थिता द्विज श्री उवाच परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं वृणीष्व यस्वे त्वष्टो वरदाहं तवागता इंद्र उवाच वरदा यदि मे देवी वराहो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्यं मेषु वरः परः स्तोत्रेण यस्तथेतेन त्वां स्तोष्यत्यब्धि संभवे स त्वया न परित्याज्यो द्वितीयोस्तु वरो मम श्री उवाच त्रैलोक्यं त्रिदशा श्रेष्ठा न संत्यक्ष्यामि वासव दत्तो वरो मया यस्ते स्तोत्राधान तुष्टया यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः मां स्तोष्यति न तस्याहं भविष्यामि पराङ्मुखी श्रीपराशर उवाच एवं ददौ वरं देवी देवराजाय वै पुरा मैत्रेय श्रीमहाभाग स्तोत्राधनतोषिता भृगोः ख्यात्या मुत्पन्ना श्रीपूर्वमुदधे पुनः देवदानवयत्नेन प्रसूता मृत्तमन्थने एवं यदा जगत्स्वामी देवदेवो जनार्दन अवतारं करोत्येषा तदा श्रीस्तस्तसाहिनी पुनश्च पद्मा दुत्पन्ना आदित्यो बुध्यता हरिः यदा तु भार्गवो राम तथा बुद्धर्णी तुयं राघवत्वे भवत्सीता रुक्मिणी कृष्णजन्मनि अन्येषु चावतारेषु विष्णोरेषा न पायिनी देवे त्वे देहेयं मनुष्यत्वे च मानुषी विष्णोर्देहानुरूपां वै करोत्यैषात्मनस्तमनम्
यश्चैतक्षणा या जन्मलक्ष्म्या यश्च पठेन्नरः श्रियो न विच्युतस्तस्य ग्रहे यावत्कुलत्रयम् पठ्यते येषुश्चैवेयं ग्रहेषु श्रीस्तुतिर्मुने अलक्ष्मीः कलहाधारा न ते श्वास्ते कदाचन एतक्ते कथितं ब्रह्मण्यं नाम ब्रह्मण्यन्मां त्वं परिप्रक्षसि क्षीराब्धौ श्रीर्यथा जाता पूर्वं भृगुसुता सदी इति सकल विभूत्य वाप्ति हेतु स्तुतिरये मिन्द्रमुखोद्गता हि लक्ष्म्या अनुदीनमिह पठ्यते नभीर्यैर्वसति न तेषु कदाचिदप्यलक्ष्मीः इति श्री विष्णुपुराणे प्रथमंशे नवमो अध्यायः। तो अब इसका हिंदी में अर्थ जो है आगे पढ़ेंगे, तब तक के लिए विराम लेंगे। हरि ओम। ओम नमः शिवाय।